नमस्कार मित्राणि शुभ संध्या। कॉन्ट्रैक्ट हाई स्कूल टीचर 22 वर्षस्य ये विद्यार्थिनः सन्ति तेषां कृते अद्य सायंकाले वयम् एकस्य अभ्यासपत्रस्य वयं कृतवन्तः। तत्र ये केपि भागं गृहीतवन्तः तेषां कृते तु अभिनन्दनानि। सम्प्रति तस्य प्रश्नपत्रस्य उत्तराणां विषये चर्चां कुर्मः। विषयः अस्ति संस्कृतभाषा मनोविज्ञानं पुनश्च संस्कृत शिक्षण संबंधी एव। प्रारंभं कुर्मः, पश्यामः प्रश्नान्। ततः पूर्वं ये केपि अत्र नूतनाः सन्ति ते चैनल सब्सक्राइब कर्तुम् अर्हन्ति, येन भवन्तः कक्षायाः प्रत्येकसूचना प्राप्स्यन्ति। पुनश्च अस्माकं यत् किमपि अभ्यासं भवति, क्विज़ भवति, तत्रापि भवन्तः भागं ग्रहीतुम् अर्हन्ति। पुनश्च फेसबुक द्वारा अपि भवन्तः अनुकरणं कर्तुम् अर्हन्ति एव, अनुसरणं कर्तुम् अर्हन्ति। तत्रापि अहं प्रत्येक वीडियोस्य सूचनाम् अपि प्रेषयामि। यदि भवन्तः टेलीग्राम समूहे न सन्ति चेत् टेलीग्राम समूहे अपि प्रविशन्तु, ततः अपि भवन्तः PDF आदिकम् अपि प्राप्स्यन्ति एव। यदि वीडियो सम्यक् भवति तर्हि लाइक करोतु, शेयर करोतु, यद् इच्छा अस्ति तदेव कुर्वन्तु। प्रारम्भं कुर्मः। प्रश्नपत्रम् इदानीं पश्यामः। पठनकौशलस्य विधिः वर्तते। भाषाशिक्षणाय 4 सोपानानि सन्ति एव। तत्र प्रारम्भिकसमये भवति श्रवणकौशलं, तदनु भाषणकौशलं, तृतीय भवति पठनकौशलम्, अन्ते अस्ति लेखनकौशलम्। अत्र प्रश्नः अस्ति पठनकौशलस्य विधिः का वर्तते। 4 विकल्पाः सन्ति एव। प्रारम्भिकसमये अस्ति अक्षरविधिः, शैक्षिकभ्रमणविधिः, कथनविधिः, अभिव्यक्तिविधिः। एकवारं पठनं पश्यन्तु। पठनं भवति ग्रहणात्मककौशलं भवति, अतः अत्र समीचीनम् उत्तरं भवति अक्षरविधिः। यदि पठनकौशलस्य विकासं कर्तुम् इच्छन्ति तर्हि प्रारम्भिकसमये अक्षराणां ज्ञानं, वर्णानां ज्ञानं, तदुपरान्त एव शब्दज्ञानं, तदुपरान्त खण्डवाक्यम्, अन्ते एव वाक्यस्य ज्ञानं यदि भवन्तः प्रयच्छन्ति तेन एव सर्वे अपि यः कोऽपि अपि पठनकौशलस्य विकासं कर्तुम् अर्हति। शैक्षिकभ्रमणविधिः एतद् नाम शिक्षादानकाले एव चलति, पठनेन सह एतस्य सम्पर्कः नास्ति। कथनं भवति भाषणमिति वक्तुं शक्नुमः एव। कथनं भवति अभिव्यक्ति, अतः एतदपि न भवति। अभिव्यक्तिविधिः, अतः एतदपि न भवति। अतः सम्यक् विकल्पः भवति अक्षरविधिः इति। परवर्ती प्रश्नं पश्यन्तु। प्रस्तावना, विषयोपस्थापनं, तुलनं, सामान्यीकरणं, प्रयोगश्च एषा पञ्चपदी केन प्रस्तुता। इदानीं यदि वयं जानीमः चेत्, यदि पाठ्ययोजनां यदि कश्चन निर्माति चेत् सः जानाति एव। प्रस्तावना, विषय उपस्थापनं, तुलना, सामान्यीकरणं, पुनश्च प्रयोगः अथवा मूल्याङ्कनम्, एतत् सर्वं भवति हर्वटीय पञ्चपद्धति। इदानीमपि शिक्षाक्षेत्रे प्रयोगं भवति हर्वटीय पञ्चपदी। अतः समुचित विकल्पः भवति अत्र हर्वटीयः इति। BP वकीलिन् महोदय, यदि भवन्तः प्रत्यक्षपद्धतिविषये यदि जानन्ति तर्हि प्रत्यक्षपद्धत्याः आरम्भकर्तारः भवन्ति BP वकीलिन् महोदयः एव। अत्र समुचित उत्तरं भवति हर्वटीय इति। हर्वटीय पञ्चपद्धति एव मध्ये प्रस्तावना, विषय उपस्थापना, सामान्यीकरणम् एतत् सर्वमेव भवति एव। परवर्ती प्रश्नं प्रति गच्छामः। यस्मिन् काव्यविधे शिक्षकः पूर्वं शब्दानां व्याख्यां करोति, ततः परं श्लोकस्य अर्थं कथयति, सा विधिः, अत्र सः इति अभवत्, सा विधिः केन नाम्ना कथिता। दण्डान्वय, खण्डान्वय, व्याख्याविधि, गीतविधि। प्रश्नः पद्यशिक्षण सम्पर्के अथवा काव्यशिक्षण सम्पर्के अस्ति। काव्ये अथवा पद्यं यदि भवन्तः पाठयन्ति तदर्थम् एकमेव उपायं भवति अथवा एका एव पद्धतिः भवति, सा भवति अन्वयविधिः। अन्वयविधिः अपि द्विविधं भवति। एकं भवति अत्र दण्डान्वयः, अन्यम् एकं भवति खण्डान्वयः एव। तत्र एव आगच्छन्ति व्याख्याविधिः, पुनश्च गीतविधिः, एते सर्वे समागच्छन्ति एव। दण्डान्वय सम्पूर्णवाक्यं वक्तव्यं गद्यरूपेण, तस्य अर्थं वक्तव्यम्, अतः अत्र समुचितं उत्तरं भवति दण्डान्वयविधिः इति। यदि खण्डान्वयविधिमध्ये किं भवति, प्रश्न उत्तरद्वारा एव श्लोकस्य अर्थम् एव जानीमः, अतः सम्यक् उत्तरम् अत्र भवति दण्डान्वयविधिः इति। परवर्ती प्रश्नं प्रति गच्छन्तु। आचार्य भरतानुसारं नाटकमञ्चनस्य शिक्षणस्य च प्रमुख उद्देश्यम् अस्ति। आचार्य भरतं वयं जानीमः, भरतस्य नाट्यशास्त्रं प्रसिद्धं भवति। भरतस्य मतानुसारं नाटकमञ्चस्थ यदि वयं कुर्मः तेन शिक्षणेन सह किम् उद्देश्यम् अस्ति। विनोदजननं, हितोपदेशजननं, विश्रान्तिजननं, एतानि सर्वाणि। समुचितं विकल्पं ये जानन्ति ते वक्तुम् अर्हन्ति एव। अत्र समुचितविकल्पः किं भवति। ऑप्शन A, B, C, D किं सम्यक् उत्तरं भवति वक्तुम् अर्हन्ति एव।
आचार्य भरतस्य मतानुसारं मंचनस्य शिक्षणस्य प्रमुख उद्देश्यं भवति जननम्, अर्थात् नाटकं पश्यामः चेत् तत्रापि जनानाम् आनन्दम् आगच्छतु, हितोपदेशमपि तत्र आगच्छतु, किञ्चित् तत्र नीतिवाक्यानि अपि भवन्तु। विश्रान्ति इत्युक्ते मन अपि अस्माकं चित्त अपि अस्माकं शान्तं भवतु। अतः नाटकमञ्चनस्य उद्देश्यत्रयं भवति: विनोदजननं, हितोपदेशजननं, विश्रान्तिजननम्। अतः अत्र समुचितविकल्पः भवति एतानि सर्वाणि इति। परवर्ती प्रश्नः अस्ति व्याकरण अनुवाद विधिः यस्मिन् विधे स्थूलात् सूक्ष्मं प्रति, सरलात् कठिनं प्रति, ज्ञानात् अज्ञानं प्रति, मनोविज्ञानात् विज्ञानं प्रति इत्यादीनां वैज्ञानिक नियमानां परिपालनं भवति, एषा विधि केन नाम्ना प्रसिद्धा? भण्डारकर विधिः, निर्बाध विधि, सरल विधि, व्याख्यान विधि। समुचितम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। व्याकरण अनुवाद विधि अनुसारं स्थूला सूक्ष्मं प्रति, सरलात् कठिनं प्रति, एतस्य अन्य नाम किम् अस्ति? अत्र समुचितविकल्पः भवति भण्डारकर विधि इति। भवन्तः व्याकरण अनुवाद विधि अथवा भण्डारकर विधि अस्माकं स्वतन्त्र वीडियो यदि दृष्टवन्तः तत्र भवन्तः जानन्ति एव। भण्डारकर विधि मध्ये किम् एव भवति? स्थूला सूक्ष्मं प्रति गच्छति नियमाः, पुनश्च सरलात् कठिनं प्रति गच्छति। अतः अत्र समुचितविकल्पः भवति भण्डारकर विधि। भण्डारकर विधि इति एतस्य नाम किमर्थम् अस्ति? यतोहि एतस्य प्रयोग भारतवर्षे गोपालकृष्ण भण्डारकर महोदय आरम्भं करोति। अतः तस्य नाम्ना एव इदानीं एषा पद्धति भारते भण्डारकर पद्धति अथवा व्याकरण अनुवाद पद्धति नाम्ना प्रसिद्धा अस्ति। परवर्ती प्रश्नं पश्यन्तु। यदि शिक्षकः शिक्षणेन सह समवेगात्मक उष्णताम् अपि प्रतिपादयति तदा शिक्षणं भवति। इत्युक्ते कश्चन शिक्षकः अस्ति, स किं करोति? शिक्षादानकाले समवेगात्मक अर्थात् छात्राणां रुचि उत्पादनार्थं किञ्चित् मध्ये मध्ये उष्णताम् इत्युक्ते कथा वदति। अनेन कः लाभः भवति? तदा तस्य शिक्षणं किं भवति? मन्दं चलति। यदि मध्ये मध्ये शिक्षणस्य नाम शिक्षादानस्य मध्ये यदि वयम् एकं कथां वदामः अथवा छात्राणाम् उत्साहवर्धनार्थम् एकं वाक्यं सुभाषितं श्रावयामः, तेन कः लाभः भवति इति प्रश्नः अस्ति अत्र। मन्दम् अस्माकं शिक्षादानं मन्दं भवति वा, त्वरितं शीघ्रं भवति वा? यदि एकं कथां वदामः चेत् अस्माकं शिक्षादानं शीघ्रं गत्या चलति वा, सामान्यं यथावत् चलति तद् भवति अथवा प्रभावी भवति? समुचित उत्तरम् अत्र भवति अस्माकं शिक्षादानं प्रभावी भवति। यदि छात्राः किञ्चित् निरुत्साहिनः भवन्ति, मध्ये मध्ये तेषां कृते एका कथा वक्तव्या, पुनश्च मध्ये मध्ये अपि कदाचित् तेषां कृते एकं वाक्यं सुभाषितमपि वक्तव्यं, येन ते पुनश्च अस्माकं कक्षा अपि प्रभावी भविष्यति। तस्मिन् क्षेत्रे अस्माकं किञ्चित् ध्यानं दातव्यमेव। परवर्ती विषय अस्ति भाषणकौशलं। प्रश्नः अस्ति भाषणकौशलं सम्पादनाय साधनं विद्यते। भाषणकौशलस्य विकासार्थं वयं किं कर्तुं शक्नुमः इति प्रश्नः अस्ति एव। कथाश्रवणं, पदक्रीडा कुर्मः, अभ्यासं कारयामः, पठनं कुर्मः। भाषणम् इति अस्ति, अतः कथा श्रावयामः चेत् अत्र श्रवणकौशलस्य विकासः भवति। पाठनं कुर्मः चेत् छात्राणां किं भवति? ग्रहणात्मकशक्तिवर्धनं भवति। अत्रापि ग्रहणशक्तिविकासः भवति। भाषणकौशलम् इत्युक्ते अभिव्यक्ति युक्तयः विषयः भवति, तदेव अस्ति। अतः इतः समुचितम् उत्तरं किं भवति? ये केपि जानन्ति कामेण्ट् बाक्स् मध्ये लिखन्तु। इतोपि वीडियो यदि सम्यक् अस्ति चेत् अन्ये साकमपि शेर् अपि कुर्वन्तु। अत्र समुचितम् उत्तरं भवति अभ्यास इति। अभ्यासमध्ये एव पदक्रीडा एकम् आगच्छति। भाषणकौशलस्य विकासार्थम् अस्माकं किं करणीयम्? अभ्यासः करणीयम्। अभ्यासमध्ये वयं क्रीडाः कर्तुं शक्नुमः। यथा क्रियापदानां व्यवहारं वयं पाठयितुम् इच्छामः, इदानीं तत्र किं कर्तुं शक्नुमः? क्रियापदक्रीडा इति एकं कर्तुं शक्नुमः। अनेन किम् अभ्यासः भवति? अभ्यासमध्ये पदक्रीडा भवति, स्पर्धा अपि भवति। सम्यक् विकल्पः अत्र अस्ति अभ्यासः इति। परवर्ती प्रश्नः अस्ति पद्यशिक्षणस्य कस्मिन् विधे प्रश्नाः व्याकरणसम्बन्धितं भवन्ति? पद्यशिक्षणं तु वयं जानीमः। पद्यशिक्षणस्य कस्मिन् विधिमध्ये प्रश्नाः व्याकरणसम्बन्धिताः भवन्ति? पद्यशिक्षणं पूर्वमेव स्पष्टतां करोमि। पद्यशिक्षणं भवति द्विविधं। मुख्यतः एकमेव अस्ति पद्यशिक्षणे, एका एव पद्धतिः अस्ति, सा भवति अस्माकम् अन्वयपद्धतिः। अन्वयपद्धतिः द्विविधं भवति। एकम् अस्ति दण्डान्वय, अन्यमेकम् अस्ति खण्डान्वय एव। एवं प्रकारेण अन्वयपद्धतिः द्विविधं भवति, अन्यथा एका एव पद्धतिः अस्ति।
दण्डान्वय मध्ये किं भवति अत्र विषयाः व्याख्यात्मकः भवति। यथा उदाहरणमेकं वदामि, जलबिन्दुनिपातेन क्रमशः पूर्यते घटः। यद्यपि एतत् सुभाषितम् अस्ति तथापि अहं गद्यरूपेण उक्तवान्। अत्र दण्डान्वय पद्धत्यां किं भवति, घटः एक जलबिन्दु पतनेन एव पूर्णं भवति। एतत् दण्डान्वय पद्धतिः अस्ति। खण्डान्वय पद्धतिः अत्र कथं चलति, खण्डान्वय पद्धतिः मध्ये भवति घटः कथं पूरणं भवति, जलः केन पतति, एवं प्रकारेण प्रश्नोत्तरात्मकः भवति। अतः अत्र प्रश्नः अस्ति, पद्यशिक्षणस्य कस्मिन् विधे प्रश्नाः व्याकरणसम्बन्धिताः भवन्ति। अत्र प्रश्नाः अपि कीदृशाः भवन्ति, अत्र प्रश्नाः अपि साक्षात् विभक्तियुक्ताः भवन्ति, किन्तु अत्र व्याकरणसम्बन्धितज्ञानप्राप्तिः न भवति। किन्तु पश्यामः चेत् दण्डान्वय पद्धत्यां व्याख्यानन्तरम् एव व्याकरणज्ञानस्य अपि प्राप्तं भवति। अतः अत्र समुचितविकल्पः भवति द्वितीयविकल्पः ऑप्शन बी एव, दण्डान्वय विधिः इति। अत्र समुचितविकल्पः अस्ति दण्डान्वय विधिः इति। परवर्ती प्रश्नं प्रति गच्छामः। कदाचित् एतस्य प्रश्नस्य उत्तरं केषां मार्क्शीट् मध्ये अशुद्धम् इति दर्शयति, क्षम्यतां, तस्य अपि शुद्धतां कृत्वा वयं प्रेषयामः एव। सामाजिकदृष्टिकोण शिक्षायाः प्रमुखम् उद्देश्यं वर्तते। सामाजिकदृष्टि अनुसारं शिक्षायाः प्रमुखम् उद्देश्यं किम् अस्ति, धनार्जनं, व्यावसायिकशिक्षाप्रदानम्, अवकाशस्य सदुपयोगं, मानवजीवनस्य सर्वाङ्गीणविकासः इति। चत्वारि विकल्पाः सन्ति एव, समुचितम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। सामाजिकदृष्टिकोणानुसारं शिक्षायाः प्रमुखम् उद्देश्यं भवति मानवजीवनस्य सर्वाङ्गीणविकासः एव। मानवस्य विकासः भवति चेत् धनार्जनं सः करोति, पुनश्च यदि यदि तस्य विकासः भवति चेत् व्यावसायिकक्षेत्रे अपि सः उन्नतिं करोति। यदि सः उत्तममानवः भवति चेत् अपि अवकाशस्य अपि सदुपयोगं करोति। अतः समुचितविकल्पः अत्र भवति मानवजीवनस्य सर्वाङ्गीणविकासः इति। परवर्ती प्रश्नं प्रति गच्छामः। दशमः प्रश्नः अस्ति, कंठस्था तु या विद्या कस्य शिक्षणपद्धत्यां मूलस्तोत्रः अस्ति। कंठस्थीकरण प्रक्रिया कस्य शिक्षणपद्धत्याः मूलस्तोत्रः अस्ति। पाठ्यपुस्तकपद्धत्येः, प्रत्यक्षपद्धत्येः, पाठशालापद्धत्येः, समन्वयपद्धत्येः। समुचितम् उत्तरम् अत्र भवति पाठशालापद्धत्यायाम् एव नियमः आसीत् किं, कंठस्थीकरणम् एव। पाठशालां यदि गुरुकुलान् प्रति यदि भवन्तः गच्छन्ति, गुरुकुलेषु छात्राः वेदानां कंठस्थीकरणं कुर्वन्ति। सा एव भवति अस्माकं पाठशालापद्धतिः। पौराणिकपद्धतिः एव आसीत्, यत्र अस्माकं कंठस्थीकरणप्रक्रिया चलति। प्रत्यक्षपद्धतिः तु भिन्ना अस्ति एव। अतः सम्यक् उत्तरम् अत्र भवति पाठशालापद्धतिः इति। परवर्ती प्रश्नः अस्ति, अध्यक्ताः विधयः काठिन्यनिवारणविधयः इति नाम्ना प्रसिद्धः। अध्यक्तविधय इति एका विधिः, नाम अध्यक्ता इत्युक्ते अधो ये विधयः सन्ति, अधोक्ता स्थाने अध्यक्ता इति अवगतम्। अधोक्ता विधयेषु वा विधिषु काठिन्यनिवारणविधय इति नाम्ना का प्रसिद्धा। उद्बोधनविधि, प्रवचनविधि, स्पष्टीकरणविधि, एते त्रयः। प्रश्नमेकवारं पुनरेकवारं स्पष्टतां कारयामि। अधोक्तविधिषु अर्थात् अधो ये विधयः सन्ति तेषु कस्य अन्य नाम अस्ति एव काठिन्यनिवारणविधिः इति। उद्बोधनविधि अथवा प्रवचनविधि, स्पष्टीकरणविधि, एते त्रयः। समीचीनम् उत्तरं यदि पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति चतुर्थविकल्पः एव, एते त्रयः एव। इत्युक्ते काठिन्यनिवारणनिमित्तम् उद्बोधनं दातुं वयं शक्नुमः, उद्बोधनद्वारा अपि काठिन्यनिवारणं कर्तुं शक्नुमः, प्रवचनद्वारा अपि काठिन्यनिवारणं वयं कर्तुं शक्नुमः, स्पष्टीकरणद्वारा अपि काठिन्यनिवारणं कर्तुं शक्नुमः। अत्र समीचीनं विकल्पः भवति एते त्रयः इति। परवर्ती प्रश्नं पश्यामः। 12 प्रश्नः अस्ति, उच्चारणशिक्षणे अनुवाचनं, प्रश्नोत्तरणं, काठिन्यनिवारणम् आदीनां च सोपान अवसरे शिक्षकेन का विधिः अनुसरणीयः। इत्युक्ते उच्चारणशिक्षणविषये यदि केवलं शिक्षकः पश्यति, अनुवाचनं करोति, पुनश्च प्रश्नोत्तरं, काठिन्यनिवारणम् इत्यादि अपि करोति च, एतत् सर्वं निवारणं च सोपान अवसरे शिक्षकेन का विधिः अनुसरणीया। एतस्मिन् समये शिक्षकः कस्याः विधेः अनुसरणं करणीयमेव। अत्र समुचितविकल्पः भवति परिष्कारविधिः एव। इत्युक्ते उच्चारणशिक्षणं शिक्षकः अत्र पश्यति, अतः प्रारम्भिकसमये अनुवाचनं करोति, अनुवाचने यत्र अशुद्धता आसीत्
पुनश्च प्रश्नोत्तराणामपि व्यवस्थां करोति। तत्रापि यत्र यत्र अशुद्धता आसीत् काठिन्यनिवारणमपि करोति, तस्मिन् समयेपि यत्र कुत्रापि अशुद्धता भवति एतत् सर्वं कस्मिन् सोपाने करोति शिक्षकः इत्युक्ते परिष्कारणविधिमध्ये एव एतत् सर्वं सः पश्यति। परवर्ती प्रश्नं प्रति गच्छामः। पाठ्यपुस्तकस्य प्रारम्भाय छात्राणां पूर्वज्ञानस्य आधारितः प्रश्नाः कथ्यन्ते। इत्युक्ते पाठस्य आरम्भे छात्राणां पूर्वज्ञानेन साकं यदि पुनश्च योजयितुं शिक्षकः इच्छति चेत् तादृशी व्यवस्था कुत्र वर्तते, नाम तादृशप्रश्नाः कीदृशप्रश्नाः भवन्ति। अत्र समुचितविकल्पः भवति प्रस्तावनात्मकप्रश्नाः इति। यदि भवन्तः इच्छन्ति चेत् मध्ये मध्ये अहं मातृभाषायाः प्रयोगं करणीयम् इति मम, तर्हि भवन्तः कामेण्ट् बाक्स् मध्ये वदन्तु एव। मातृभाषायाः प्रयोगद्वारा अपि प्रश्नानाम् अवगमनमपि कारयिष्यामि। सामान्यरूपेण एतस्यैव करोमि। पाठ्यपुस्तकर आरम्भरे अर्थात् विषयटिକୁ पढ़ाइबा पूर्वरु छात्रମାନଙ୍କ पूर्वज्ञान सहित जोड़िबा पई शिक्षक जो प्रश्न गुडी को पचारि थाए बा शिक्षक जो प्रश्न गुडी करिथांती सेही विधिटिକୁ कोन बोली कुआ जाउछि। पूरा सिंपल उत्तर एठी होछि प्रस्तावनात्मक प्रश्न। प्रस्तावना पे आमे विषयटिକୁ उपस्थापन करिया पूर्व जो प्रश्न करिथौ ताको प्रस्तावनात्मक प्रश्न बोली कुआ जाइते। परवर्ती प्रश्न रहिछि भाषा शिक्षण कौशलेषु अंतिमं कौशलं किम् अस्ति। अत्यन्तः सरलः प्रश्नः अस्ति एव। भाषा शिक्षण कौशलेषु अंतिमं कौशलं यदि वदामः चेत् तत्र अंतिमं भवति लेखनम् एव। प्रारम्भिकसमये श्रवणं, द्वितीये भाषणं, तृतीये पठनम्, अन्ते अस्ति एव चतुर्थं लेखनम् इति। एतस्मिन् चतुर्षु कौशलेषु चतुर्णां कौशलानां विषये अहं भिन्न भिन्न वीडियो कृतवान्। यदि भवन्तः तद् न दृष्टवन्तः उपरि ऐ बटन् मध्ये वीडियो सम्प्रति समुपलब्धः वर्तते, भवन्तः तत्र गत्वा एव द्रष्टुम् अर्हन्ति एव। परवर्ती प्रश्नः पश्यन्तु। व्याकरण शिक्षण विधिषु एषा विधि न परिगण्यते। यदि भवन्तः व्याकरण शिक्षण सम्बन्धीय वीडियो दृष्टवन्तः तर्हि एतस्य प्रश्नस्य उत्तरमपि प्रदातुं भवन्तः अधिकाधिक समर्थाः भवन्ति। व्याकरण शिक्षण विधिषु एषा विधि न परिगण्यते। अभिनय विधि, आगमन विधि, निगमन विधि, आरोह विधि। अत्र समीचीनम् उत्तरं भवति अस्माकं अभिनय विधि इति। यतोहि अभिनय विधि नाटकशिक्षादाने एव आवश्यकं भवति। आगमन निगमन विधिद्वयं पुनश्च आरोह विधि पद्धति एते सर्वे व्याकरण शिक्षादाने एव प्रचलन्ति। अतः सम्यक् अत्र उत्तरं भवति अभिनय विधि। आगमन निगमन एतस्य विधिद्वयस्य यदि कः नाम स्रष्टा वर्तते सः भवति अरस्तु महोदयः एव। परवर्ती प्रश्नः अस्ति अध्यापकेन काव्यमयं वातावरणं कस्यां पाठ्ययोजनायां षष्टन्यं व्याकरण पाठ्ययोजनायां, नाटक पाठ्ययोजनायां, पद्य पाठ्ययोजनायां, गद्य पाठ्ययोजनायां। प्रश्न एवं वर्तते यदि अध्यापक अर्थात शिक्षक जदि निज क्लास टी को काव्यमय जदि करबाकू चाहूची तो सेइतिपई ताकू केउ पाठ्ययोजना को अवलंबन करबाकू पड़िबो। यदि आमे क्लास रे पद्य कविता रूपक क्लास रो माहौल करियो चाहूछन ताले सेइतिपई हमु कोन करियार अछि ना पद्य पाठ्ययोजनां कोन तत्र भवेत् अस्माकं पद्य पाठ्ययोजनायां निर्माणमेव अस्माकं करणीयमेव। अस्तु अग्रे पश्यामः। विचार संप्रेषणस्य प्रभावी माध्यमो अस्ति। विचार संप्रेषणम् अर्थात् अस्माकं चिन्तनं यद् अस्ति तस्य चिन्तनस्य अग्रे प्रेषणं तदर्थं कः समुचित उपायः अस्ति, तदर्थं कः समीचीनः भवति। विचार संप्रेषण निमन्ते प्रभावी माध्यम किय होइथाय अभिव्यक्ति शैली कौशल भाषा। अत्र समीचीनम् उत्तरं जे जानति वक्तुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं भवति भाषा एव। अस्माकं विचार संप्रेषणाय भाषा एव अस्माकं सहायतां करोति एव। प्रत्यहम् एवं प्रकारेण प्राक्टिस् सेट् अभ्यासं भविष्यति। प्रत्यहं 30 प्रश्नानां वयम् अभ्यासं कुर्मः एव। सामान्यतः अनुवाद कति भेदाः भवन्ति इत्युक्ते प्रश्नः भवन्तः अवगन्तुम् अर्हन्ति इति चिन्तयामि। अनुवादस्य कति भेदाः सन्ति इति प्रश्नः अस्ति एव। अर्थात् अनुवाद शिक्षणस्य इति वक्तुम् अपि पारयामः। 4, 3, 5, 7 एव। सम्यक् उत्तरं जे जानन्ति वक्तुम् अर्हन्ति एव। अत्र अहमेव स्पष्टतां करोमि। अनुवाद शिक्षणाय 3 भेदाः सन्ति। पुस्तकेषु कुत्रचित् 2 इति अपि लिखितं भवति। अतः कन्फ्यूस् मा भवन्तु। अत्र 3 अथवा 2 एव शुद्धं भवति। 2 एकवारं स्पष्टतां करोमि। अक्षरानुवाद प्रारम्भिकसमये अस्ति। अनन्तरम् अस्ति अनुकरणानुवाद इति। इतोपि तृतीय अस्ति भावानुवाद। एवं प्रकारेण अनुवाद 3 भागेषु विभक्तः अस्ति। अक्षरानुवाद, अनुकरणानुवाद, भावानुवाद। अक्षरानुवाद किं करोमि, स्पष्टतां करोमि। अक्षरं दृष्ट्वा एव अनुवादं करणीयं। यदि
एकं कश्चन पुस्तकस्य अनुवादं करोति, तदा आङ्ग्लपुस्तकमस्ति, तदा सः करोति वन्स् अपन् ए टैम्, तत्र सः तथैव करोति, एकदा कश्चन एवं प्रकारेण सः करोति, तद् अक्षरयुक्तम् अभवत्। अनुकरण अनुवाद इत्युक्ते तत्र कश्चन नाम अनुकरणं कृत्वा सः यथा अनुवादं कृतवान् तद् दृष्ट्वा एव अस्माकं लेखनम्। अन्ते अन्ते अस्ति भावानुवाद, सः सम्पूर्णं पाठं पठति एव भावानुवादे। यः अनुवादकः भवति सः सम्पूर्णं पाठं पठति भावानुवादे। पाठं पठनात् परं तमेव किञ्चित् भिन्नरूपेण, किञ्चित् अधिकशब्दैः अथवा किञ्चित् न्यूनशब्दैः एव यदि लिखति तदेव भवति नाम भावानुवादः। यथा रामायणस्य तुलसीदासः भावानुवादं कृतवान्, वाल्मीकिरामायणं तुलसीदासः भावानुवादं कृतवान् एव, किन्तु कुत्रापि अक्षरानुवादः नास्ति। अक्षरानुवादः भवति चेत् अन्य कस्यायं भाषायामपि नास्ति एव अक्षरानुवादः, सर्वत्र भावानुवादः एव अस्ति। अस्तु, भिन्नविषयः अस्ति, भावानुवादः अथवा अनुकरणानुवादः एव अस्ति एव। अस्तु, सामान्यतः अनुवादस्य कति भेदाः सन्ति इत्युक्ते त्रयः इति भवन्तः लेखितुं पारयन्ति, अन्यथा द्वयमिति अपि लेखितुं पारयन्ति। यदि उभय भवति चेत् तत्र भवन्तः द्वयमिति एव नाम सम्यक् रूपेण चयनं कुर्वन्ति, यतोहि पुस्तके माध्यमिकशिक्षापरिषद पुस्तके द्वयमिति एव लिखितम् अस्ति। परवर्ती प्रश्नः अस्ति, NCERT इति संस्था कस्मिन् क्षेत्रे कार्यं करोति? अत्यन्तः सरलः प्रश्नः, न जानामि कथम् एकः शून्यम् अङ्कम् आनीतवान्। अत्यन्तः सरलः प्रश्नः अस्ति एव। राष्ट्रीयशिक्षाक्षेत्रे कार्यं करोति, राष्ट्रीयशैक्षिक अनुसन्धान प्रशिक्षण परिषद अस्ति, राष्ट्रीययुवशिक्षणक्षेत्रो अस्ति, राष्ट्रीयविश्वविद्यालयक्षेत्रम् अस्ति। समीचीनम् अत्र उत्तरं भवति राष्ट्रीयशैक्षिक अनुसन्धान प्रशिक्षण परिषदे भवति अस्माकं NCERT। अग्रे पश्यामः। प्रश्नः परीक्षण मूल्याङ्कन सन्दर्भात् एव अस्ति। अधिवक्ता परीक्षा मौखिक परीक्षायां नास्ति। अधिवक्ता इति जानन्ति, अधिवक्ता इत्युक्ते भवति वकील। वकील इत्युक्ते यः कोर्ट मध्ये भवति, ओडिया भाषा वदामः वकीलो इति। अधिवक्ता परीक्षा मौखिक परीक्षा द्वारा न भवति। प्रायः अधिकाधिक परीक्षा भवन्तः द्रष्टुम् अर्हन्ति, लिखितपरीक्षा भवति अथवा मौखिक परीक्षा भवति। केषुचित् स्थानेषु किं भवति, नीलपत्र निर्माण परीक्षा इत्युक्ते ब्लू प्रिंट। यदि भवन्तः वकील निमित्तम् अपि कदाचित् परीक्षां दत्तवन्तः तर्हि LLB मध्ये भवन्तः द्रष्टुम् अर्हन्ति। तत्र कीदृशाः प्रश्नाः भवन्ति, कुत्रचित् कीदृशी घटना अभवत्, तदर्थं भवन्तः किं करिष्यन्ति, तदनुगुणम् एकं ब्लू प्रिंट निर्माणं करोतु। ब्लू प्रिंट निर्माणानुगुणमेव तत्र अङ्कान् अपि ते प्राप्नुवन्ति। अतः अत्र सम्यक् उत्तरं भवति नीलपत्र निर्माण परीक्षा। शलाका परीक्षा तु न चलति, पारम्परिक एव परीक्षा वर्तते। शास्त्रार्थ परीक्षा तु इदानीमेव न दृश्यते एव, साक्षात्कार अपि न भवति। अत्र समीचीनविकल्पः भवति नीलपत्र निर्माण परीक्षा इति। परवर्ती प्रश्नः अस्ति, विन्यास प्रेरण कौशलस्य अपरनाम अस्ति। विन्यास प्रेरण कौशलस्य अपरनाम किम् अस्ति? प्रश्नोत्तर कौशलं, प्रस्तावनात्मक कौशलं, अन्वेषण प्रधान कौशलं, श्यामपट्ट कौशलं। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्र समीचीनम् उत्तरं भवति प्रस्तावनात्मक कौशलं। विन्यास प्रेरणम् अर्थात् अस्माकं चिन्तनं यदस्ति, पाठस्य मुख्यलक्ष्यं यदस्ति तदेव तत्र प्रेरणं, तस्मिन् क्षेत्रे अस्माकं प्रेरणम् एव भवति प्रस्तावना कौशलं। परवर्ती प्रश्नं प्रति गच्छामः। व्यवहारिक कौशलम् इत्यस्य गुणस्य ग्रहणं कस्मात् विधेः भवति? व्यवहारिक कौशलस्य विकासः कस्मिन् विधे एव भवति? पाठ्यपुस्तक विधितः, व्याकरण अनुवाद विधितः, पाठशाला विधितः, प्रत्यक्ष विधितः। समुचितम् उत्तरं ये जानन्ति ते वक्तुम् अर्हन्ति एव। व्यवहार कौशलम् इत्यस्य गुणस्य ग्रहणं प्रत्यक्ष विधिद्वारा एव भवति। इत्युक्ते संस्कृतेन सह व्यवहारं, संस्कृतेन कथनं, संस्कृतेन भाषणं सः कुतः ज्ञास्यति? नाम प्रत्यक्ष विधिद्वारा एव एतत् सर्वं सः करोति एव। प्रत्यक्ष विधिद्वारा शिक्षकः छात्रान् नाम पाठयति, तत्र संस्कृतेन वदति, संस्कृतेन भाषणं भवति। अतः प्रत्यक्ष विधिद्वारा एव तस्य व्यवहारे कौशलताम् अपि आगच्छति। सम्पूर्ण कक्षा संस्कृतेन चलति, अतः छात्रः अपि संस्कृतं तत्र अवगच्छति। अतः सम्यक् उत्तरम् अत्र भवति प्रत्यक्ष विधिः इति। परवर्ती प्रश्नः अस्ति, प्रोफेसर BP वकील महोदयेन का विधि प्रतिपादयति? पूर्वमेव नाम वयम् एतस्मिन् विषये चर्चां कृतवन्तः एव। प्रोफेसर BP वकील महोदय कस्याः विधेः प्रतिपादितः?
अत्र चत्वारविकल्पाः सन्ति प्रत्यक्षविधिः व्याकरणविधिः पाठ्यपुस्तकविधिः पुनश्च व्याख्याविधिः इति पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति प्रत्यक्षविधिः। प्रोफेसर् बी.की. वकील् महोदय प्रत्यक्षविधिरेव स्रष्टा अटन्ति। सर व्याकरणविधेः स्रष्टा भारते भवति भण्डारकरः एव, श्री गोपालकृष्ण भण्डारकरः एव व्याकरणविधेः एव स्रष्टा भवति। प्रत्यक्षविधेः स्रष्टा 1956 इति वक्तुं शक्नुमः। 1956 तमवर्षे एव प्रत्यक्षविधेः एव आरम्भः भवति, किन्तु 18 शताब्द्याम् एव व्याकरणविधेः एव प्रारम्भं भवति, किन्तु एतस्य 19 शताब्द्यां प्रायः 1956 तमवर्षे एव जापान् प्रदेशे अथवा जापान् प्रदेशे एव एतस्य आरम्भः भवति। एतद् भण्डारकरविधिः 18 शताब्द्याम् एव भवति। प्रत्यक्षविधिः इत्युक्ते तत्र संस्कृतं संस्कृतेन एव पाठनीयं, भाषां भाषाद्वारा एव पाठनीयं। परवर्ती प्रश्नः अस्ति हर्वटीय पञ्चपद्धति इत्यस्य विधेः विकसितं रूपं किम्? यत् अस्माकम् अस्ति हर्वटीय पञ्चपद्धति, एतस्य अन्यमेकं नाम किम् अस्ति इति प्रश्नम् अत्र करोति पुनरेकवारं। विश्लेषणात्मकविधिः, मूल्याङ्कनविधिः, व्याकरणविधिः, व्याख्याविधिः। समीचीनम् उत्तरं यदि भवन्तः अत्र प्राप्तुम् इच्छन्ति किञ्चित् सामान्यरूपेण चिन्तयन्तु एव। व्याकरणविधिः व्याख्याविधिः एतत्तु न सम्भवति एव, यतोहि एतद् हर्वटीय पञ्चपद्धति अन्यनामं पृच्छति। अतः सम्यक् उत्तरम् अत्र भवति मूल्याङ्कनविधिः इति। मूल्याङ्कनविधिः एव हर्वटीय पञ्चपद्धतेः इदानीन्तन विकसितनाम एव भवति। परवर्ती प्रश्नः अस्ति भाव अभिव्यक्तेः सर्वोत्तमसाधनं विद्यते। भावानाम् अभिव्यक्तिनिमित्तं सर्वोत्तमसाधनम् अस्माकं किम् अस्ति? व्याकरणं, सूत्रं, भाषा, श्लोकः। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। अत्यन्तं सरलः एव प्रश्नः अस्ति, संशयः कस्यचित् अपि न भवेत् एव। भाव अभिव्यक्तेः सर्वोत्तमसाधनम् अत्र भवति भाषा, यतोहि भाषा मध्ये व्याकरणं नाम संश्लिष्ट अस्ति, भाषा मध्ये एव सूत्राणि सन्ति, भाषा मध्ये एव श्लोकाः सन्ति, तत् सम्यक् विकल्पः भवति एव भाषा। अहं मम मनोभावं यदि कस्याचित् पुरतः यदि प्रकटयितुम् इच्छामि तदर्थं किम् आवश्यकं? भाषा आवश्यकं। यदि तस्य भाषायाः व्याकरणस्य ज्ञानम् अपि कदाचित् मम सविधे न भवति तथापि मम कृते कापि समस्या नास्ति एव। यथा मनोभावं यदि कस्यचित् तेलुगु इति जनः अस्ति, सः तेलुगुभाषायां मम सामान्यज्ञानम् अस्ति, तेलुगुभाषा सम्बन्धे अहं कञ्चित् बालकं तत्र तेलुगुभाषया वार्तालापं कर्तुम् इच्छामि, तर्हि तत्र आवश्यकं किम् अस्ति? तेलुगुभाषा एव आवश्यकी अस्ति मम कृते। तेलुगुव्याकरणं न जानामि चेत् तत्र चलिष्यति, तेलुगुसूत्रं व्याकरणसूत्राणि अपि न जानामि चेत् तत्रापि तदपि चलिष्यति, यदि तेलुगुसम्बन्धि गीतानि अपि न जानामि तथापि चलिष्यति, यदि तेलुगुभाषाम् अहं जानामि। अतः भाव अभिव्यक्तिनिमित्तं सर्वोत्तमं साधनम् अस्ति अस्माकं भाषा एव। परवर्ती प्रश्नः अस्ति संस्कृतभाषायाः शिक्षणाय कौशलानां स्वाभाविकक्रमः विद्यते। नाम अस्माकं यानि 4 कौशलानि सन्ति तस्य सम्बन्धी एव प्रश्नः अस्ति एव। ये केपि एतत् पश्यन्ति तदेव नाम उत्तराणि वक्तुं शक्नुवन्ति एव। संस्कृतभाषायाः शिक्षणाय कौशलानां स्वाभाविकक्रमः कः अस्ति एव? श्रवणं, भाषणं, पठनं, लेखनं। भाषणं, श्रवणं, पठनं, लेखनं। परवर्तिकाले अस्ति पठनं, लेखनं, श्रवणं, भाषणं, लेखनं, भाषणं, श्रवणं, पठनं। यदि वदामः चेत् तत्र समीचीनविकल्पः भवति एव प्रथमविकल्पः एव। भाषां यदि भवन्तः शिक्षादानं कर्तुम् इच्छन्ति भाषां, तत्र अस्माकं किं भवेत्? प्रारम्भिकसमये श्रवणकौशलस्य विकासः, तदुपरान्त भाषणकौशलस्य विकासः, तदुपरान्त पठनकौशलस्य विकासः, अन्ते गत्वा लेखनकौशलस्य विकासं कुर्मः चेत् छात्रस्य व्याकरणज्ञानं छात्रस्य भाषाज्ञानं वर्धते एव। यथा पश्यामः आङ्ग्लभाषायाः विकासः छात्राणां किमर्थं न भवति? तस्य कारणं भवति तत्र लेखनं, पाठनं, भाषणं, श्रवणम् एवं एषा प्रक्रिया अस्ति, अतः न भवति। किन्तु संस्कृतभाषायां क्षम्यतां मातृभाषायां किं भवति? प्रारम्भिकसमये श्रवणं भवति, तदुपरान्त भाषणं, तृतीये पाठनं भवति, अन्ते गत्वा लेखनं चलति। अतः मातृभाषा अस्माकं मूर्धन्यस्थानम् अस्माकं शरीरेषु स्वीकरोति एव। परवर्ती प्रश्नः अस्ति संस्कृतशिक्षणस्य प्रयासः स्यात्। संस्कृतशिक्षाप्रदानस्य अस्माकं प्रयासः किं भवेत्? नाम ऊर्ध्वमुख, अधोमुख, अन्तर्मुख, निम्नमुख। समीचीनम् उत्तरं जानीमः एव वयं। संस्कृतशिक्षणस्य यदि मुख्यम् उद्देश्यम् अथवा मुख्यं प्रयासम् अस्माकम् ऊर्ध्वमुख एव भवेत्। परवर्ती प्रश्नः अस्ति गुरु आदौ नियमपूर्वकपाठः। शिक्षकः प्रारम्भिकसमये किं करोति? नियमरूपेण सः पठति। एतादृशपठनं कीदृशं पठनम् इति उच्यते? बोधज्ञानं, लब्धज्ञानं, तत्र किञ्चित् वर्णं परिवर्तयामः। बोधज्ञानं, लब्धज्ञानं,
आदर्शवाचनम् अनुवाचनम् इति। समीचीनविकल्पः अत्र भवन्तः वक्तुम् अर्हन्ति एव। अत्र समुचितविकल्पः भवति एव आदर्शवाचनं। शिक्षकः प्रारम्भिकसमये आदर्शवाचनम् एव करोति, आदर्शवाचनात् परमेव छात्राः अनुवाचनं कुर्वन्ति। अनन्तरमेव तत्र काठिन्यनिवारणं भवति, अशुद्धिसंशोधनं, काठिन्यनिवारणम्, एते सर्वे पद्धतयः तत्र चलन्ति। किन्तु गुरु आदौ नियमपूर्वक पठति चेत् तद्भवति आदर्शवाचनम् इति। प्रबन्धलेखः क्रियते। लेखनसम्बन्धीय वीडियो गतदिने एव अहं निर्मितवान्। एतद् न दृष्टवन्तः ऐ बटन् मध्ये अस्ति, गत्वा द्रष्टुम् अर्हन्ति एव। प्रबन्धलेखः क्रियते श्रुतलेखविधिना, अनुलेखविधिना, प्रतिलेखविधिना, रचनालेखविधिना। सम्यक् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। प्रबन्धलेखः चलति अस्माकं रचनालेखविधि। प्रबन्ध इत्युक्ते रचनासम्पर्कीय भवति, अतः रचनालेखविधिद्वारा एव अस्माकं प्रबन्धलेखः एव चलति। परवर्ती प्रश्नः अस्ति, अक्षरस्य अनुकरणेन विहितः लेखः कीदृशलेखः? अक्षरं यदि अनुकरणं कृत्वा लिखामः चेत् तद् भवति अनुलेखः इति। यथा लेखनविषये भवन्तः जानन्ति एव, लेखन चतुर्षु भागेषु विभक्तः: अनुलेखः, प्रतिलेखः, श्रुतलेखः, रचनालेखः। ह्यस्तन एव कश्चन माम् उक्तवान् एव सुलेखः त्रिविधम् इति, किन्तु पुस्तकस्य किञ्चित् वयम् अवलोकनं कुर्मः चेत् तत्र चत्वारविधिः इति भवति। तदपि सत्यमपि, यतोहि अन्ते तस्य भाषाविकासः कथम् अभवत्, यदि सः रचनालेखने यदि सिद्धहस्तः भवति चेत् तस्य भाषाविकासः अभवत् इति वयं वक्तुं शक्नुमः। अतः सुलेखाय चत्वारविधयः सन्ति इति वक्तुं पारयामः एव। अस्तु मित्राणि, एतदेव अद्यतन एव केचन प्रश्नाः आसन्, येषाम् उत्तराणि भवन्तः पूर्वं दत्तवन्तः। इदानीं मूल्याङ्कनमपि भवन्तः स्वस्य कृतवन्तः इति चिन्तयामि। विरमामि मित्राणि, पुनः मिलामः आगामि सत्रे। तावत्पर्यन्तं विरमामि। धन्यवादः। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि।